Nirvana Shatakam. Shankaracharya wrote the Nirvana Shatakam when he was 8 years old and was seeking to find his Guru near the Narmada river. He found Guru Govinda Bhagavatpada near the Narmada river, and Guru asked Shankaracharya, "Who are you?" By this question, Shankaracharya answered with the stanzas of the Nirvana Shatakam, and once after listening this, Guru Bhagavatpada accepted him as his disciple. मनोबुद्ध्यहङ्कारचित्ता निनाहं मनोबुद्ध्यहङ्कारचित्ता निनाहं न च श्रोत्रजीवे न च घ्राणनेत्रे न च श्रोत्रजीवे न च घ्राणनेत्रे न चाव्योमभूमिर्न तेजो न वायो न चाव्योमभूमिर्न तेजो न वायो चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न च प्राणसंज्ञो न वै पञ्चवायु न वा सप्तधातुर्न वा पञ्चकोशा न च प्राणसंज्ञो न वै पञ्चवायु न वा सप्तधातुर्न वा पञ्चकोशा न वाक्पाणिपादो न चोपस्थपायो न वाक्पाणिपादो न चोपस्थपायो चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न मे द्वेषरागो न मे लोभमोहौ मदो नैव मे नैव मात्सर्यभावा न मे द्वेषरागो न मे लोभमोहौ मदो नैव मे नैव मात्सर्यभावा न धर्मो न चार्थो न कामो न मोक्षा न धर्मो न चार्थो न कामो न मोक्षा चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञा
न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञा अहं भोजनं नैव भोज्यं न भोक्ता अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न मे मृत्युशङ्का न मे जातिभेदा पिता नैव मे नैव माता न जन्म न मे मृत्युशङ्का न मे जातिभेदा पिता नैव मे नैव माता न जन्म न बन्धुर्न मित्रं गुरुर्नैव शिष्या न बन्धुर्न मित्रं गुरुर्नैव शिष्या चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहम् अहं निर्विकल्पो निराकाररूपो विभूत्वाश्च सर्वत्र सर्वेन्द्रियाणाम् अहं निर्विकल्पो निराकाररूपो विभूत्वाश्च सर्वत्र सर्वेन्द्रियाणाम् न चासङ्गतं नैव मुक्तिर्न मेया न चासङ्गतं नैव मुक्तिर्न मेया चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं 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 शिवोऽहम्